मङ्गलाचरणं कुर्मः। प्राणानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्नासुव मुनित्रयं नमस्कृत्य सूक्तिः परिभागजा वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिः विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिगात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। कानिचन सूत्राणि वयं गते पाठे पठितवन्तः। अद्य कानिचन अग्रिमाणि सूत्राणि पठामः। समासस्वरप्रकरणसम्बद्धानि। तत्र अग्रिमं सूत्रं भवति विस्पष्टादीनि गुणवचनेषु इति। एतत् सूत्रम् अस्य सूत्रस्य पदच्छेदादिकं पश्यामः। विस्पष्टः आदिः येषां तानि विस्पष्टादीनि भवन्ति। बहुव्रीहिसमासः गुणं वक्ति इति गुणवचनं तेषु गुणवचनेषु अथवा गुणं वक्ति इति गुणवचनेषु सम्यक् गुणं वक्ति इति गुणवचनं बहुत्वविवक्षायां गुणवचनेषु इति। तत्पुरुषे तुल्यार्थतृतीया कृत्या इत्यादि सूत्रद्वारा तत्पुरुषे इति अनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदमिति द्वयं पदम् अनुवर्तते। तत्र सूत्रस्य अर्थः कः अत्र पश्यन्तु। गुणवचनेषु परेषु व्याख्याया नाम तत्पुरुषसमासे गुणवाचकाः शब्दाः यदा उत्तरपदत्वेन भवन्ति पूर्वपदानि च विस्पष्टादिगणे पठितानि शब्दस्वरूपाणि च यदा भवन्ति तदा तानि पूर्वपदानि प्रकृत्या स्युः। नाम प्रकृतिभावः तत्र स्वरस्य भवति इति सूत्रस्य अर्थो भवति। तत्र उदाहरणमस्ति विस्पष्टकटुकम् इति। तत्र कथयति अग्रे विस्पष्टशब्दः गतिरनन्तरः इत्याद्युदात्तः इति। नाम विस्पष्ट इति शब्दः यः अस्ति सः एकं सूत्रं पूर्वं पठितं भवति अथवा अन्यत्र पठितं भवति गतिरनन्तरः तेन सूत्रेण तस्य आद्युदात्तता भवति विस्पष्टशब्दस्य। वि इति अतः उदात्तः जायते प्रकृते गतिरनन्तरः इत्यनेन। ततः उत्तरपदं यदस्ति अत्र कटुकं तद् गुणवाचकम् अस्ति गुणवचनेषु इत्युक्तं खलु। कटुशब्दः गुणपर्यायेषु भवति। मधुराम्ललवणकटुकषाय तिक्ताः ये सन्ति तेषु अन्यतः। तत्र समासानन्तरं समासान्तोदात्तत्वं प्राप्तं भवति केन समासस्य इत्यनेन सूत्रेण। अतः विस्पष्टादीनि गुणवचनेषु इत्यनेन पूर्वपदप्रकृतिस्वरः भवति। ततः यः वि अस्ति सः उदात्तः एकः अवशिष्यते। तथा अन्यानि यानि पदानि सन्ति तेषां शेषनिघातः भवति। पकारोत्तरवर्ती यः अकारः अस्ति सः च तत्र स्वरितः भवति। अन्ये अचः तु एकश्रुतित्वमत्र प्राप्नुवन्ति इत्यस्ति। प्रकृतसूत्रेण तु इदमेव कृतं यत् तदेव पूर्वपदप्रकृतिस्वरः अपि कृतः इति अस्ति। एषः अत्र अस्ति विशेषः। बुध्यते वा मान्यः? आं महोदय। हा। ततः अग्रे पृच्छते विस्पष्टे इति किम् इति। नाम विस्पष्टादिगणपठितानि शब्दस्वरूपाणि तानि भवेयुः इति। विस्पष्टादिगणे पठिताः शब्दाः भवेयुः इति शब्दस्वरूपाणि तानि भवेयुः इति। यदि तस्मिन् गणे नास्ति तर्हि तु
परमलवणम् इत्यत्र परमपूर्वपदमस्ति, लवणं गुणवाचकम् उत्तरपदम् अस्ति, अतः अत्र पूर्वपदपरपरिसरत्वं न भवति इति अस्ति अत्र विषयः। ततः अन्यत् प्रत्युदाहरणं प्रस्तौति गुणेति किम् इति। महोदय, मम ध्वनिः श्रूयते वा? अधुना श्रूयते महोदय, वदतु। तत्र भवतां ध्वनिः न श्रुतमिति मया उक्तम्। एवं वा? ओहो हो, तथा वा? अधुना श्रूयते? आम्, अधुना एव श्रूयते। सम्यक्। तर्हि विस्पष्टेति इति किम् इति यत् प्राक्तनं प्रत्युदाहरणम् अस्माभिः मया उक्तं तद् श्रुतं वा अथवा तदपि न न श्रुतं? न महोदय। अस्तु, वदामि तदेव। यत्र न श्रूयते तदनुक्षणं वदतु। यदि भवत्याः शब्दः अपि मया न श्रूयते तर्हि सन्देशं स्थापयतु इन्बाक्स् मध्ये। अस्तु। आम्, तर्हि तत्र पूर्वपदानि विस्पष्टादिगणे पठितानि यानि सन्ति तानि एव भवेयुः इत्यस्ति। विस्पष्टादिगणे यदि तानि पूर्वपदानि न सन्ति तर्हि तु पूर्वपदप्रकृतिस्वरत्वं न भवति इति अत्र उच्यते। अतः तदेव प्रत्युदाह्रियते। विस्पष्टेति किं नाम, विस्पष्टादिगणे एव पठिताः शब्दाः पूर्वपदत्वेन अपेक्षिताः इति किमर्थमुच्यते? तदर्थं तत्र उच्यते परमलवणम् इति। अत्र परमशब्दः पूर्वपदम् अस्ति, परन्तु विस्पष्टादिगणे नास्ति, अतः कारणात् पूर्वपदप्रकृतिस्वरः अपि अत्र न भवति इति अत्र विशेषः अवगन्तव्यः। सम्यक्। आम् महोदय, सम्यक्। ततः कथयति गुणेति किं न, उत्तरपदानि गुणवचनानि भवेयुः। पूर्वपदं विस्पष्टादिगणे पठितेषु शब्देषु अस्ति चेदपि उत्तरपदं यदि गुणवचनं नास्ति तदापि एतत् पूर्वपदप्रकृतिस्वरत्वं न भवति इत्युच्यते। अतः प्रकृतिविस्पष्टब्राह्मणः इति अस्ति प्रयोगः। अत्र उत्तरपदं यदस्ति तद् गुणवाचकं नास्ति, गुणवचनं नास्ति, अतः अत्रापि पूर्वपदप्रकृतिस्वरत्वं न भवति इति भावः। ततः विस्पष्टादिगणे के शब्दाः सन्ति तानपि पठति। विस्पष्ट, विचित्र, व्यक्त, सम्पन्न, पण्डित, कुशल, चपल, निपुण इत्यादयः विस्पष्टादिगणे पठिताः शब्दाः भवन्ति इति अस्ति अत्र विशेषः। स्पष्टम्? आम् महोदय, स्पष्ट। भवत्याः क्रमे अग्रिमं सूत्रमस्ति कुमारश्च इति। अत्र अस्ति इदं सूत्रम्। एतत् सूत्रं किं कथयति इति वयं किञ्चित् पश्यामः। आम्। हा, तत्र कुमारः इति प्रथमविभक्तेः एकवचनान्तं भवति, च इति अव्ययं भवति। कर्मधारये इति अनुवर्तते। कुतः अनुवर्तते चेत् इतः पूर्वं पठितं यत् सूत्रमस्ति, षड्जामकं पापवत्सु भावे कर्मधारये, अस्मात् सूत्रात् कर्मधारये इत्यनुवर्तते। तर्हि सूत्रस्य अर्थो भवति यत् कर्मधारय समासे पूर्वपदं, तत्र पूर्वपदं कुमार इति यदा भवति तदा तस्य प्रकृतिस्वरत्वं भवति इति अर्थः। कुमारश्रमण इत्युच्यते। ततः कथयति कुमार शब्दः अन्तोदात्तः, भिषोन्तोदात्तः इत्यनेन प्रायः। न न, तथा न। कुमारशब्दः अन्तोदात्तः कथमिति चेत् कुमारक्रीडायामिति धातुरेव अस्ति, कुमार इति धातुः एव अस्ति। तस्मात् धातोः नन्दिग्रहीपजादिभ्यः लुणिन्यच इत्यनेन अच् प्रत्ययः भवति। अच् अस्ति चित्, अतः चितः इत्यनेन अन्तोदात्तता प्रकृते भवति। ततः कुमारी चासौ श्रवणा च इति विग्रहे कुमारश्रवणादिभिः अनेन सूत्रेण समासः भवति। समासेन कुमारश्रमणा इति प्रयोगः सिद्धः भवति। अत्र समासस्य इत्यनेन समासान्तोदात्तता प्राप्ता भवति, परन्तु कुमारश्च इत्यनेन सूत्रेण प्रकृतिभावः भवति इत्यस्ति विशेषः। ततः नाम पूर्वपदम् अस्ति खलु कुमार, तत्र प्रकृतिभावः भवति इति अत्र अस्ति विषयः। सम्यक्। आम् आम् महोदय, अवगतम्।
अग्रे अस्ति भवत्याः सूच्यां सूत्रं बह्वन्यतरस्याम् इति। तत् सूत्रं बह्वन्यतरस्याम् अग्रे अस्ति प्रायः पश्यामि। अत्र अस्ति बह्वन्यतरस्य तर्हि तत्र सूत्रस्य पदच्छेदः कथमिति चेत् बहु इति प्रथमाविभक्तेः एकवचनान्तं भवति, अन्यतरस्यामिति सप्तमी विभक्तिप्रतिरूपकम् अव्ययं भवति। आम्, इतः पूर्वं सूत्रमेकं पठितम्, इगन्तकालकपालभगालशरावेषु द्विगौ इति। तस्मात् सूत्रात् प्रकृते तत्समग्रमपि सूत्रम् अनुवर्तते, इगन्तकरालभराल इत्यादि समग्रमपि सूत्रम् अनुवर्तते। अत्र अस्ति पश्यतु सूत्रम् एतद् इगन्तकारकपालभरालशरावेषु द्विगौ येषु परेषु पूर्वं प्रकृत्य नाम एते शब्दाः यदा परतः भवन्ति, इगन्ताः काल कपाल भगाल शर शराब, एते शब्दाः यदा परतः भवन्ति तदा पूर्वपदं तत्र प्रकृत्या तिष्ठति, नाम स्वरान्तरं तत्र न भवति इत्युच्यते। तर्हि एतत् सर्वमपि अनुवर्तते बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदमिति अनुवर्तते। ततः आम्, प्रकृते बहुशब्दः अस्ति खलु, उदाह्रियते, किम् उदाह्रियते, किं कथ्यते, बहुशब्दस्तथा वा एषः तु सूत्रार्थः उक्तः विकल्पनं बह्वरत्निः इत्युच्यते। बहुशब्दः अन्तोदात्तः इति कथयति। प्रकृते बहुशब्दः यः अस्ति सः अन्तोदात्तः भवति। बहुमास्याः बहुकपालाः सर्वेषु अपि उदाहरणेषु तस्य यणि उदात्तस्वरितयोः इति भवति। अर्थात् तत्र उदात्तस्वरितयोर्यणः स्वरितोनुदात्तस्य इति सूत्रेण यणभूतः यः वकारः ततः परतः यः अनुदात्तः तस्य स्थाने स्वरितत्वविधानं भवति इति पङ्क्तेः सामान्यः अर्थः। अस्तु, उदाहरणं पश्यामः, एकम् उदाहरणं साधयामः, अन्यत्र तथैव विचाराः सन्ति। बह्वरत्निः इति अस्ति, तत्र बह्वः अरत्नयः प्रमाणम् अस्य। अरत्नि इति परिमाणवाचकः कश्चन शब्दविशेषः वेदे प्रयुज्यते, मापविशेषकः। तर्हि बहु अरत्नि इत्यत्र समासः भवति। बह्वरत्निः इत्यस्ति खलु, तत्र मात्र च प्रत्ययप्रसङ्गे तद्धितार्थोत्तरपदसमाहारे चैतन्येन समासः अत्र भवति, द्विगुसमासः। यत् शब्दः अपि सङ्ख्यावाचकः भवति, बहुगणवतुबुद्धिसङ्ख्या इति उक्तत्वात्। तस्य मात्र च प्रत्ययस्य प्रमाणे लोदिगुर्नित्यम् इत्यनेन लोपः भवति। तर्हि बहु अरत्नि बह्वरत्नि इति सिद्धं भवति। बहुशब्दः अन्तोदात्तः भवति इति उक्तमेव। ततः समासस्य इत्यनेन अन्तोदात्तता अत्र प्राप्तः भवति। परतः अरत्नि इति इगन्तः शब्दः अपि अस्ति, अतः बह्वन्यतरस्याम् इत्यनेन सूत्रेण पूर्वपदप्रकृतिस्वरः जायते। बहुशब्दः उदात्तः तस्य इगोयणचि इत्यनेन वकारः जायते, तदनन्तरम् उदात्तयणोः स्वरितोनुदात्तस्य इत्यनेन सूत्रेण वकारस्य स्थाने वकारात् परतः अनुदात्तस्य स्वरितविधानं भवति इति सर्वम् अस्ति अत्र। ततः शेषनिघातादिकम् इत्यादिकं यथम् अत्र ज्ञातव्यं भवति। एवमेव बहुमास्यः बहुकपालः इत्यादिषु अपि एवमेव विचाराः पूर्वपदप्रकृतिस्वरसम्बद्धाः द्रष्टव्याः मन्यः। स्पष्टम्? आम् महोदय, आम् महोदय। ततः भवत्याः अग्रे सूच्यां सूत्रमस्ति कार्तकौजपादयश्च इति। पश्यामः कुत्र अस्ति। दिष्टि सप्तमी परिवृत्य इति अस्ति। ततः राज्य शनि
आचार्यसङ्ख्या कार्थकौजपादयः अत्र अस्ति पश्यतु एकसप्ततितमम् एतत् सूत्रं भवति तर्हि प्रकृते पश्यामः किं कथयति एतत् सूत्रम् कार्तकौजप कार्तकौजपः आदिः येषां ते कार्तकौजपादयश्च एवं विग्रहः अत्र भवति कार्तकौजपादयः इति प्रथमाविभक्तेः बहुवचनान्तं भवति च इति अव्ययं भवति इतः प्राक्तनपठितेषु सूत्रेषु तत्र राजन्य बहुवचनद्वन्द्वेन्धकवृष्णसु इति सूत्रात् एतत् सूत्रस्य एकदेशः द्वन्द्वे इत्यनुवर्तते बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते ततः प्रकृते सूत्रस्य अर्थः नाम तदेव कारतकौजपादिगणे पठिताः ये शब्दाः सन्ति तेषां द्वन्द्वे पूर्वपदं यदस्ति तत् प्रकृत्या नाम प्रकृतिस्वरत्वेन तिष्ठति इति भावः उदाहरणमस्ति कार्तकौजपौ इति तर्हि प्रकृते कार्त अपि च कुजप अनयोः समासः भवति ततः किमुच्यते तत् कृतस्य इदं कुजपस्य इदम् इति ण्यन्ता इति अण्णन्तत्वात् एतौ न तस्येदमित्यनेन इत्यर्थे कृतशब्दात् अण विधीयते तदा कार्तशब्दः सिद्धः भवति कुजपशब्दात् यदा अण विधीयते तदा कौजपशब्दः सिद्धः भवति सम्यक् तर्हि अत्र द्वन्द्वसमासे किं भवति प्रकृतसूत्रं यद् वर्तते हा अत्र किं भवति समासस्य इत्यनेन सूत्रेण समासान्तोदात्तता प्राप्ता भवति परन्तु कार्तकौजपादयश्च इत्यनेन पूर्वपदप्रकृतिस्वरः भवति इति भावः एवमेव अन्यदुदाहरणम् अत्र अस्ति सावर्णिमाण्डूकेयौ इत्यस्ति तर्हि सावर्णिशब्दात् सावर्णिमाण्डूकेयौ मण्डूकशब्दात् ढक् प्रत्ययं कृत्वा माण्डूकेय इति शब्दः सिद्धः भवति तर्हि सावर्णिश्च माण्डूकेयश्च इति द्वन्द्वे समासस्य इत्यनेन अन्तोदात्तता प्राप्ता भवति परन्तु कार्तकौजपादयश्च इत्यनेन पूर्वपदप्रकृतिस्वरः प्रकृतिभावः अत्र भवति इति अस्ति विशेषः सम्यक् मन्यः आम् महोदय। अस्तु अग्रे पश्यामः किम् अस्ति चतुर्थी तदर्थे इत्यस्ति पश्यामः कुत्र अस्ति सूत्रम् महान् इति नास्ति अतः क्षुल्लकस्य देवे उष्ट्रः गौः कुरुगार्हत अग्रे गच्छामः मृगेर्वाच्यं पन्या ब्रह्मणायाम् अग्रे पश्यामः हा अत्र अस्ति चतुर्थी तदर्थे सप्तति तमम् एतत् सूत्रं भवति एकक्षणः तर्हि एतत् सूत्रं किं कथयति इति चेत् हम्म, चतुर्थी प्रथमाविभक्तेः एकवचनान्तं भवति तदर्थे इति सप्तमी विभक्तेः एकवचनान्तं भवति तस्मै इदं तदर्थम् चतुर्थी इति प्रथमान्तं भवति बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदमिति अनुवर्तते सूत्रस्य कः अर्थः चतुर्थ्यन्तार्थाय यत् तद्वाचिनि उत्तरपदे चतुर्थ्यन्तं प्रकृत्या नाम उत्तरपदं चतुर्थ्यन्तार्थं भवेत् चतुर्थ्यन्तार्थविचारः तदर्थार्थपरिहितसुरक्षितैः इति सूत्रे क्रियते तत्र विस्तरेण चर्च्यते शङ्कुतया खण्ड यूपायदारु यूपदारु यूपायदारु यूपदारु इति अत्र प्रदत्तमेव अस्ति यूपाय इति चतुर्थ्यन्तं भवति विग्रहे चतुर् चतुर्थ्यन्तार्थः दारु इति भवति अतः प्रकृते एतादृशस्थितौ पूर्वपदं प्रकृतिस्वरत्वं प्राप्नोति तर्हि यूपदारु इति यः शब्दः वर्तते अत्र आम् तदेव नाम समासस्य इत्यनेन अन्तोदात्तता भवति परन्तु चतुर्थी तदर्थे इत्यनेन प्रकृतिस्वरः जायते इति अस्य विशेषः सम्यक् आम् महोदय।
अग्रिमं सूत्रं वर्तते अर्थे इति। अर्थे इति किं कथयति इति चेत् अर्थे परे नाम अर्थशब्दः यदा परतः भवति तदा चतुर्थ्यन्तं प्रकृत्या तिष्ठति अनुवृत्त्यादिकम् अनुवृत्त्यादिना एषः अर्थः लभ्यते। देवार्थम् इत्यस्ति। तर्हि देवाय इदम् इति विग्रहे अर्थेन नित्यसमासः विशेषलिङ्गता च वक्तव्या इति वार्तिकेन समासः भवति देवार्थम् इति जायते। अत्रापि तदेव अस्ति समासस्य इत्यनेन अन्तोदात्तता प्राप्ता भवति परन्तु अर्थे इत्यनेन पूर्वपदप्रवृत्तिसमत्वम् अत्र अवगन्तव्यं भवति। सम्यक् मान्यः। आम् महोदय। अग्रिमं सूत्रमस्ति भवतां क्रमे क्ते च इति। क्ते च इति सूत्रं किं कथयति? क्ते इति सप्तम्यन्तम् अस्ति च इति अव्ययपदं भवति। तदेव चतुर्थी तदर्थे इत्यतः चतुर्थी इत्यनुवर्तते बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदमित्यनुवर्तते ततः सूत्रस्य अर्थः क्रियते क्तान्ते परे चतुर्थ्यन्तं प्रकृत्या नाम क्तप्रत्ययान्तं यदा परतः भवति तदा तदा प्रकृतिस्वरत्वं तत्र भवति समासस्य इति प्रबाध्य तर्हि गोभ्यः हितं गोहितं चतुर्थी तदर्थार्थफलितविवक्षिते इत्यनेन समासः भवति समासस्य इत्यनेन अन्तोदात्ततया प्राप्ता भवति तस्याः बाधः क्ते च इत्यनेन सूत्रेण भवति पूर्वपदप्रकृतिस्वरत्वविधानेन इत्यस्ति विषयः। स्पष्टं वा मान्यः? आम् महोदय। अस्तु अग्रिमं सूत्रं पश्यामः किम् अस्ति कर्मधारये निष्ठा इत्यस्ति। कर्मधारये इति सप्तमीविभक्तेः एकवचनान्तं भवति। अनिष्ठा न निष्ठा अनिष्ठा नैतत्पुरुषसमासो भवति प्रथमाविभक्तेः एकवचनान्तमिदम् अस्ति। क्ते च इत्यतः क्ते इत्यनुवर्तते बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या इति च अनुवर्तते पूर्वपदमिति च अनुवर्तते। सूत्रस्य अर्थः भवति क्तान्ते परे पूर्वम् अनिष्ठान्तं प्रकृत्या नाम क्तप्रत्ययान्तं पदं यदि परतः भवति तर्हि पूर्वपदं यदि निष्ठान्तं नास्ति तर्हि तादृशस्य तत्र प्रकृतिस्वरत्वं भवति श्रेणीकृताः श्रेणिशब्दः आद्युदात्तः इति अत्र उक्तं वर्तते। श्रेण्यादेः कृतादिभित्तिनेन समासः भवति आद्युदात्ताः अपि एषः इङ् इत्यादिनित्यमित्यनेन भवति। अस्तु समासादिकं जायते श्रेणीकृता इति शब्दे समासस्य इत्यनेन अन्तोदात्तता प्राप्ता भवति परन्तु कर्मधारये निष्ठा इत्यनेन पूर्वपदप्रकृतिवृत्तम् अत्रापि अवगन्तव्यं भवति एवमेव पूगकृताः इत्यत्रापि पूगशब्दः अन्तोदात्तः भवति। कर्मधारये किं श्रेण्या कृतं श्रेणीकृतम् अत्र तृतीया समासः अस्ति कर्मधारय समासः नास्ति अतः प्रकृतिस्वरत्वम् अत्रापि न भवति। ततः अनिष्ठा किम् अनिष्ठा इति किमर्थम् उक्तं कृताकृतं प्रकृतिपूर्वपदम् उत्तरपदं पूर्वपदं निष्ठान्तम् अस्ति अतः अत्र अपि समासस्य इति इत्येतस्य निषेधः न भवति नाम पूर्वपदप्रकृतिस्वरत्वं न भवति अपि तु अन्तोदात्ततादिकं सर्वं यथा यथं प्रवर्तते इति भावः। सम्यक् वा मान्यः? आम् महोदय। अग्रिमं सूत्रं भवति तृतीया कर्मणि अहीने द्वितीया पश्यामः किम् अस्ति अग्रे अनुसरिते वक्तव्यं तृतीया अत्र अस्ति तृतीया कर्मणि द्व्यशीतितमं सूत्रमिदं भवति। द्वितीया तृतीया इति प्रथमाविभक्तेः एकवचनान्तं भवति कर्मणि इति सप्तमीविभक्तेः एकवचनान्तं भवति क्ते च इत्यतः क्ते इत्यनुवर्तते प्रकृत्या पूर्वपदमिति च अनुवर्तते सूत्रस्य अर्थः कर्मवाचके क्तान्ते परे नाम कर्मार्थे विहितः यः क्तप्रत्ययः सः अन्ते भवति यस्य तदन्ते परतः तृतीयान्तं पूर्वपदं यद् भवति तत् प्रकृत्या भवति प्रकृतिस्वरः तत्र भवति इति भावः। त्वोदासः इति तत्र उच्यते उदाहरणं यदि प्रकृते त्वया ऊताः त्वोता त्वोता त्वया ऊता त्वोता इति उच्यते त्वया ऊताः नाम रक्षिताः इति तर्हि पूर्वपदमत्र अस्ति युष्मत् तस्य त्व इति अवशिष्यते उत्तरपदमस्ति ऊत इति तत्र जस् विभक्तेः परतः आज्यस्य सुगितेन असुगागमः भवति अतः त्वोतास् इति शब्दः जायते वस्तुतः त्व उत आज्यस्य सुगितेन असुक् त्व उत असुक्
ऊतास् अथवा ऊतास् तर्हि अत्र किं भवति त्वया इति पूर्वपदमस्ति खलु तृतीयान्तम् यः समासे त्व इति रूपेण दृश्यते यत् तस्य समासस्य इत्यनेन अन्तोदात्तत्वं प्राप्तमासीत् परन्तु तृतीया कर्मणि इत्यनेन पूर्वपदप्रभृतिस्वरः भवति इति अस्ति अत्र विषये एवं रुद्रहतः रुद्रः रुद्रेण हतः एवं विग्रहे प्रकृते तृतीया समासः भवति ततः तदेव समासस्य इत्यनेन प्राप्तान्तोदात्तता बाधिता भवति पूर्वपदप्रकृतिस्वरत्वं च भवति इति कर्मवाचिके कृतान्ते परे अत्रापि ऊतः इत्यत्रापि क्तप्रत्ययः कर्मण्यर्थे विहितः वर्तते रुद्रेण हतः इत्यत्रापि हतः इत्यत्रापि क्तप्रत्ययः कर्मार्थे अस्ति महाराजहतः इत्यत्रापि हत इत्यत्र कृतान्ते अस्ति रुद्रशब्दः तु रगन्त रक् प्रत्ययान्तः अस्ति अतः तत् सर्वव्यवस्थां ज्ञापयन् अस्ति किमपि नास्ति एतेषु उदाहरणेषु सर्वत्रापि समासस्य इति या अन्तोदात्तता प्राप्ता तस्याः बाधः भवति अतः प्रकृतिस्वरत्वमेव अत्र भवति इति भावः कर्मणि इत्युक्तं कर्मवाचके क्तान्ते परे यदि कर्मार्थे नास्ति कर्तृर्थे अस्ति तदा तु एषा व्यवस्था न भवति रथेन यातः इत्यत्र कर्तृर्थे क्तप्रत्ययः अस्ति रथयातः अतः प्रकृते पूर्वपदप्रवृत्तिस्वरत्वं न भवति इति भावः स्पष्टं वा मन्ये आम् महोदय। अस्तु अन्यानि सूत्राणि गतिरनन्तरः इत्यादि प्रभृतीनि तानि श्वः द्रक्ष्यामः अद्यतनपाठः तर्हि उपसंहरीत मङ्गलं कुर्मः कश्चन प्रश्नश्चेत् वयं प्रष्टुं शक्नुमः यथा मङ्गलं कुर्मः महोदय तत् मम आम् इतः सम्बद्धस्तु प्रश्नः नास्ति महोदय, अवगतं सर्वम्। अस्तु तर्हि मङ्गलं कृत्वा विचारयामः एकक्षणं मङ्गलं कृत्वा रिकार्ड् आफ् करिष्यामि अस्तु अस्तु वा आम् महोदय, अस्तु श्रूयते ननु मम ध्वनि? अधुना श्रूयते ॐ श्रौत्रार्हन्ति च निजुर्निर्महर्षिभिरहृदिमम् तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तु पञ्चमाध्यायप्रतिमः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यः ऋषिभ्यः गुरुभ्यश्च नमः